वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे अतिथिप्राध्यापकरूपेण व्याकरणविभागे कार्यरतः अस्मि। अधुना भूवादयो धातवः इति सूत्रमधिकृत्य अहं बोधयितुम् इच्छामि। अत्र पाठे भूवादयो धातवः इति सूत्रस्य अर्थः, इति शब्दस्य भूवादयः इति शब्दस्य विग्रहः, तदर्थः, भूवादयः इति शब्देन लब्धं दलद्वयं, तद्दलयोः किं प्रयोजनम् इति विषयमधिकृत्य, एवमेव अत्र सूत्रे शब्दरत्नव्याख्यायां शब्दरत्नकारेण हरिदीक्षितेन किं प्रोक्तम् इत्येतेषु विषयेषु च किञ्चित् बोधयितुम् अहम् इच्छामि। भूवादयो धातवः इति सूत्रं धातुसंज्ञा विधीयते सूत्रेण अनेन। को नाम धातुः इति प्रश्ने क्रियावाचकत्वे सति भ्वादिगणपठितत्वं धातोः लक्षणम् इति कथ्यते। अयमर्थः सूत्रात् कथं निष्पन्नः इति विचारः अत्र पाठे स्पष्टीभविष्यति। एतल्लक्षणस्य दलसार्थक्यं च अस्मिन् पाठे स्पष्टीभविष्यति। क्रियावाचकत्वम् इति दलाभावे ताबन्त इति शब्दस्य द्वितीया विभक्ति एकवचने याः इति रूपं न स्यात्, यः इत्यनिष्टं स्यात् इति। तत्र आतो धातोः इति सूत्रेण आकारस्य लोपः स्यात् इति प्रतिपाद्यते। तदुत्तरं भ्वादिगणपठितत्वम् इति दलाभावे भूधातोः भावे प्रयोगे भूयते इत्यस्य धातुसंज्ञा स्यात्। अस्मिन् विषये दीक्षित शब्दरत्नकारयोः मतभेदः दृश्यते। दीक्षितः भ्वादिगणपठितत्वमिति दलाभावे भावे प्रयोगे भूयते इत्यादीनां धातुसंज्ञापत्तिं प्रदर्शयति। शब्दरत्नकारः हरिदत्तस्तु आणवयति, वट्टयति इत्यादीनाम् अपभ्रंशाणां क्रियावाचकानां धातुसंज्ञापत्तिं प्रदर्शयति। तदेतत् सर्वम् अत्र पाठे निरूप्यते, स्पष्टीभविष्यति च। अत्र चर्चनीयाः विषयबिन्दवः वर्तन्ते। प्रथमः अंशः भूवादयो धातवः इति सूत्रार्थः। अस्मिन् प्रथमे अंशे भूवादयः इति शब्दस्य विग्रहः कथं क्रियते इत्युच्यते। तत्रैव द्वितीयः अंशः भवति भूवादयः शब्दात् दलद्वयलाभः। तदुत्तरं द्वितीयः अंशः भवति क्रियावाचकत्वदलसार्थक्यम्। अस्मिन् द्वितीये अंशे अंशद्वयं क्रियावाचकत्वदलाभावे कुत्र दोषः, कथं दोषः इति। द्वितीये अंशे क्रियावाचकत्वदलयोजने कथं स च दोषः परिहृतो भवति इति। तदुत्तरं तृतीयः अंशः भवति भ्वादिगणपठितत्वदलप्रयोजनम्। अत्रापि भ्वादिगणपठितत्वदलाभावे कथं दोषः, कुत्र दोषः इति। तत्रापि दोषद्वयं दीयते। भ्वादिगणपठितत्वदलाभावे प्रथमं दूषणं, भ्वादिगणपठितत्वदलाभावे द्वितीयं दूषणं। तदुत्तरं भ्वादिगणपठितत्वदलयोजने तद्दोषपरिहारः कथम् इति। एतदुत्तरं चतुर्थः अंशः भवति शब्दरत्नोक्तदिशा दलप्रयोजनविचारः। तत्र क्रियावाचकत्वदलसार्थक्यं शब्दरत्नदिशा। तत्र क्रियावाचकत्वदलाभावे कुत्र दोषः, कथं दोषः इति। क्रियावाचकत्वदलयोजने तद्दोषवारणम्। एवं भ्वादिगणपठितत्वम् इति दलस्य किं प्रयोजनं, तद्दलसत्वे तद्दलाभावे कुत्र दोषः, कथं दोषः, तद्दलयोजने तद्दोषपरिहारश्च। इत्थम् अस्मिन् क्रमे अत्र एते विचाराः मया प्रस्तूयन्ते। आदौ भूवादयो धातवः इति सूत्रार्थम् अधिकृत्य पश्यामः। तत्र आदौ भूवादयो इति शब्दस्य विग्रहः
भूवादयो धातवः इति हि सूत्रम्। भूवादयः धातवः इति पदच्छेदः। धातुसंज्ञा विधीयते अनेन सूत्रेण। भूश्च वाश्च भुवौ इति द्वन्द्वसमासः क्रियते अत्र। आदिश्च आदिश्च आदि इति एकशेषः क्रियते। प्रथमः यः आदिशब्दः सः प्रभृत्यर्थकः। द्वितीयः यः आदिशब्दः सः सदृशार्थकः। भू इत्यस्य प्रभृत्यर्थके आदिशब्दे अन्वयो भवति। तेन भूप्रभृति इत्यर्थः लब्धः। ततः पश्चात् वा शब्दस्य सदृशार्थकादिशब्दे अन्वयो भवति। तेन वा सदृशः इत्यर्थः लब्धः। तथा च भुवौ आदि येषां ते ते भूवादयः। तथा च ये भूवादयः सन्ति ते धातवः भवन्ति, धातुसंज्ञकाः भवन्ति इति सूत्रार्थः सिद्धः। धातुसंज्ञाया फलं तु धातोः इत्यस्मिन् अधिकारे विहितानां तिङ् कृत् यङ् सन् विकरणप्रत्ययानां सिद्धिरेव। एतदतिरिच्य ते प्राक् धातोः इत्यत्र उपसर्गाणां धातोः अव्यवहितपूर्वत्र विधानमपि प्रयोजनं भवितुम् अर्हति। स्वरविधायक प्रकरणे च प्रयोजनं दृश्यते। भूवादयो धातवः इत्यत्र भूवादयः इत्यस्मात् शब्दात् दलद्वयलाभः कथम् इति विचारमधिकृत्य इदानीं पश्यामः। भू इत्यस्य प्रभृत्यर्थक आदिशब्दे अन्वयः भवति इत्युक्तम्। एवं च भू इत्यस्य प्रभृत्यर्थक आदिशब्दे अन्वयात् भ्वादिशब्दात् भूप्रभृति इत्यर्थः सिद्धः। तथा च भूप्रभृति शब्दस्य भ्वादिदशगणपठितत्वम् इत्यर्थः सिद्ध्यति। वा शब्दस्य सदृशार्थक आदिशब्दे अन्वयात् वादिशब्दात् वा सदृशः इत्यर्थः च लब्धः। अत्र वा इत्यनेन वा गतिगन्धनयोः इति धातुः गृह्यते। तथा च वा सदृशः इत्युक्ते सादृश्यं क्रियावाचकत्वरूपेण अत्र स्वीक्रियते। तथा च वा सदृशः इति शब्दस्य क्रियावाचकत्वम् इत्यर्थः सिद्धो भवति। तथा च भूवादयः इति शब्दस्य भ्वादिगणपठितत्वे सति क्रियावाचकत्वम् इत्यर्थः लभ्यते। एवं च भूवादयः इति शब्दात् भ्वादिगणपठितत्वे सति क्रियावाचकत्वम् इति दलद्वयं लभ्यते। तेन भूवादयो धातवः इत्यस्य सूत्रस्य भ्वादिगणपठितत्वं क्रियावाचकत्वं च धातुत्वम् इत्यर्थः लब्धः। इदमेव धातोः लक्षणम् इति स्वीक्रियते। भ्वादिगणपठितत्वे सति क्रियावाचकत्वं धातोर्लक्षणम् इति। एवं लक्षणे अस्मिन् धातोः दलद्वयम् आगतं। भ्वादिगणपठितत्वम् इत्येकं दलं, क्रियावाचकत्वम् इत्यपरं दलम्। इत ऊर्ध्वं लक्षणे अस्मिन् धातोः दलद्वयं किमर्थम् अन्यतरद्दलम् अलम् इति मत्वा दलसार्थक्यस्य विचारः क्रियते। क्रियावाचकत्वदलसार्थक्यम् अधिकृत्य आदौ निरूप्यते। आदौ क्रियावाचकत्वम् इति दलाभावे कुत्र दोषः, कथं दोषः इति च विषयमधिकृत्य प्रस्तौमि। भ्वादिगणपठितत्वे सति क्रियावाचकत्वं धातोः लक्षणं सम्पन्नम्। अस्मिन् लक्षणे दलद्वयं दृश्यते। क्रियावाचकत्वम् इत्येकं दलं, भ्वादिगणपठितत्वम् इत्यन्यद् दलं। क्रियावाचकत्वम् इति दलाभावे भ्वादिगणपठितत्वमेव धातोर्लक्षणं स्यात्। भ्वादिगणपठितत्वमात्रोक्तौ भ्वादिदशसु गणेषु दृश्यमानानाम् अथवा पठितानां शब्दस्वरूपाणां धातुः इति संज्ञा सिद्ध्यति। तेन ताबन्त यच्छब्दो यो वर्तते या इति तस्य शब्दस्वरूपस्य भ्वादिदशसु गणेषु अन्यतमस्मिन् अदादिगणे पठितेन या इति शब्दस्वरूपेण तुल्यत्वात् तस्य टाबन्त यच्छब्दस्य या इति शब्दस्वरूपस्यापि धातुत्वं सिद्ध्यति। अर्थात् टाबन्त यच्छब्दस्य या इति शब्दस्वरूपस्य धातुसंज्ञा
सिद्धा भवति। या इति शब्दस्वरूपस्य भ्वादिदशसु गणेषु अन्यतमस्मिन् अदादिगणे दर्शनात् तस्यापि धातुसंज्ञा सिद्धा भवति। तस्य धातुत्वे सति का हानिः कः दोषः इति चेत् अग्रे उच्यते। सर्वनामसम्यकात् यच्छब्दात् द्वितीया बहुवचने शस् प्रत्यये कृते यद् शस् इति स्थिते अनुबन्धलोपे विभक्तिनिमित्तकत्यदाद्यत्वे पररूपे च कृते य अस् इति जाते स्त्रीत्वविवक्षायाम् अजादीनाम् अकारान्तस्य च वाच्यमित् स्त्रीत्वं तस्मिन् द्योत्ये टाप् स्यात् इत्यर्थकेन अजाद्यतष्टाप् इति सूत्रेण टापि य आ अस् इत्यवस्थायां सवर्णदीर्घे च कृते या अस् इति जाते प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे च कृते यास् इति जाते ऋत्वविसर्गयोः कृतयोः याः इति रूपं सिद्ध्यति। क्रियावाचकत्वमिति दलाभावे इदं रूपं न स्यात्। या अस् इत्यवस्थायाम् अस्य धातुत्वे आकारान्तो यो धातुः तदन्तस्य भस्य अङ्गस्य लोपस्यादित्यर्थकेन आतो धातोः इति सूत्रेण या इत्यत्र आकारस्य लोपे यः इत्यनिष्टरूपं स्यात्। यतः अस्य या इति शब्दस्वरूपस्य अदादिगणे दृश्यमानेन या इति शब्दस्वरूपेण तुल्यत्वात् धातुसंज्ञाया प्रसक्त्या। अतः यः इत्यनिष्टरूपं स्यात्। एतादृश अनिष्टपरिहाराय क्रियावाचकत्वम् इति दलं योजनीयम्। क्रियावाचकत्वम् इति दले योजिते सति नायं दोषः, अयं दोषश्च परिहृतो भवति। तत् कथम् इति विचारम् अत्र अग्रे प्रस्तूयते। अस्मिन् धातुलक्षणे क्रियावाचकत्वम् इति दले योजिते सति भ्वादिगणपठितत्वम् इति क्रियावाचकत्वं च धातुत्वम् इति धातुलक्षणं पर्यवस्यति। एवं च इदानीं केवलानां भ्वादि दशसु गणेषु दृश्यमानानाम् अथवा पठितानां शब्दस्वरूपाणां धातुसंज्ञा न, अपितु तेषां क्रियावाचकत्वं च इदानीम् अपेक्षते। तादृशानाम् उभयविधानां भ्वादिदशसु गणेषु दृश्यमानानां तथा क्रियावाचकानां च शब्दस्वरूपाणाम् एव धातुसंज्ञा इत्यर्थः सिद्ध्यति। अर्थात् भ्वादिदशसु गणेषु दृश्यमानानां शब्दस्वरूपाणाम् येषां क्रियावाचकत्वं च प्रसिद्ध्यति तेषामेव धातुसंज्ञा इत्यर्थः संपद्यते। अतः तावन्तयच्छब्दस्य या इति शब्दस्वरूपस्य भ्वादिदशसु गणेषु अन्यतमस्मिन् अदादिगणे पठितेन या इति शब्दस्वरूपेण तुल्यत्वेपि न तेन टाबन्तयच्छब्देन काचित् क्रिया प्रतिपाद्यते इति कारणात् तस्मिन् शब्दस्वरूपे क्रियावाचकत्वधर्मः विहन्यते। अतः टाबन्तयच्छब्दस्य या इति शब्दस्वरूपस्य न धातुसंज्ञा नापि तद्वारा आतो धातोः इति सूत्रेण आकारस्य लोपः स्यात्। तथा च भ्वादिगणपठितत्वे सति क्रियावाचकत्वम् इति धातुलक्षणे दलद्वयमपि निवेशनीयमेव। तदेतदुक्तं ग्रन्थकर्त्रा क्रियावाचिनः किं याः पश्यसि इत्यादौ धातुत्वं मा भूत् सति हि तस्मिन् आतो धातोः इति हि स्यात् इति। अत्र विषये भट्टोजिदीक्षित हरिदीक्षितयोः मतभेदः न दृश्यते। उभावपि क्रियावाचकत्वम् इति दलस्य समानमेव प्रयोजनं कथयतः। एतदनन्तरं भ्वादिगणपठितत्वम् इति दलस्य प्रयोजनम् अधिकृत्य पश्यामः। भ्वादिगणपठितत्वदलाभावे कः दोषः इति। भ्वादिगणपठितत्वदलाभावे द्वौ दोषौ प्रवर्तेते। तत्र आदौ प्रथमं दोषमुक्त्वा ततः परं द्वितीयं दोषम् अत्र कथयामि। आदौ भ्वादिगणपठितत्वदलाभावे प्रथमः दोषः कथं जायते, कुत्र जायते इति आदौ पश्यामः। भ्वादिगणपठितत्वे सति क्रियावाचकत्वं धातोः लक्षणं सम्पन्नम्। अस्मिन् लक्षणे दलद्वयं वर्तते।
भ्वादिगणपटितत्वम् इति क्रियावाचकत्वम् इति च। भ्वादिगणपटितत्वम् इति दलाभावे क्रियावाचकत्वमात्रोक्तौ हिरुक् पृथक् इत्याद्यव्ययानां धातुसंज्ञा स्यात्। हिरुक् पृथक् इत्याद्यव्ययानां क्रियावाचकत्वात् तेषां धातुत्वं स्यात्। तथा सति तेभ्यः अव्ययेभ्यः क्रियावाचकेभ्यः अव्ययेभ्यः तिङ् प्रत्ययाः स्युः। अतः तद्वारणाय भ्वादिगणपटितत्वम् इति वक्तव्यम्। एवमुक्ते सति हिरुक् पृथक् इत्याद्यव्ययानां क्रियावाचकत्वेऽपि न तेषां वादिदशसु गणेषु कुत्रापि पाठः। अतः वादिदशसु गणेषु तेषाम् अविद्यमानत्वात् क्रियावाचकत्वं तेषाम् अस्ति चेदपि धातुसंज्ञा न भवति। अतः धातुसंज्ञाया अभावात् न तेभ्यः तिङ् प्रत्ययोत्पत्तिः इति वादिगणपटितत्वम् इति दलयोजनेन हिरुक् पृथक् इत्याद्यव्ययानां धातुसंज्ञा वार्यते। एतदुत्तरं वादिगणपटितत्वदलाभावे द्वितीयः दोषः अत्र कथ्यते। इत्थं वादिगणपटितत्वमिति दलाभावे दूषणम् एकम् अभिधाय दूषणान्तरम् अभिधत्ते ग्रन्थकारः। शिष्ये इत्यस्य भावार्थकतिङन्तस्य धातुसंज्ञा स्यात् इति। किमर्थमत्र दोषद्वयं वक्तव्यं? पूर्वोक्तदूषणे किञ्चित् अस्वारस्यमस्ति इति कारणात् द्वितीयं दूषणम् अभिधत्तं ग्रन्थकारेण। किं तदस्वारस्यं यत् प्रथमदूषणे अस्ति इति चेत् उच्यते तच्च अस्वारस्यं क्रियायावाचकः क्रियावाचकः। तर्हि का नाम क्रिया? साध्यत्वेन प्रतीयमानक्रियाया बोधक एव क्रियावाचकः इति कथ्यते अत्र सूत्रे। तर्हि अत्र प्रश्नः समुदेति किं नाम क्रियायाः साध्यत्वेन प्रतीयमानत्वम् इति। तदुच्यते यत्र क्रियान्तराकाङ्क्षा नोदेति तदेव साध्यत्वेन प्रतीयमाना क्रिया इति। यथा गच्छति पिबति इति कथिते सति न कापि क्रियान्तरविषयकाकाङ्क्षा जायते। यत्र क्रियान्तराकाङ्क्षा नियमेन जायते सा सिद्धरूपा क्रिया इत्यभिधीयते, न तु साध्यरूपा इति। तथा च हिरुक् पृथक् इत्यादिभ्यः अव्ययेभ्यः क्रियायाः प्रतीतावपि न सा क्रिया साध्यत्वेन प्रतीयते अपि तु सिद्धत्वेनैव प्रतीयते। अतः अत्र सूत्रे क्रियावाचकशब्देन न तेषां ग्रहणं संभवति। अतः वादिगणपटितत्वदलाभावेऽपि तेषां क्रियावाचकत्वाभावात् एव तेषां धातुसंज्ञा वार्यते। अतः दूषणान्तरम् अभिहितम्। अतः द्वितीयः दोषः उक्तः ग्रन्थकारेण। कुत्र? शिष्ये इत्यादीनां भावार्थकतिङन्तानां धातुत्वं स्यादिति दोषः अभिहितः। लक्कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण अकर्मकेभ्यः धातुभ्यः एव भावे तिङ्विधानं बोध्यते। तथा च तस्य धातुत्वे का हानिः इति चेदुच्यते आदेच उपदेशेशिति इति हि सूत्रम्। उपदेशे एजन्तस्य धातोः आत्मं स्यात् न तु शिति इति तदर्थः। तथा च शिष्ये इत्यस्य धातुसंज्ञायां सत्यां तस्य च एजन्तत्वात् अत्रापि आदेच उपदेशेशिति इति सूत्रेण आत्मं स्यात्। तथा सति अनिष्टरूपं स्यात्, शिष्ये इति रूपं न स्यात् इत्यापत्तिः दीयते। अतः एतद्दोषपरिहाराय भ्वादिगणपटितत्वम् इति दलं निवेशनीयं वर्तते। यद्यपि शिष्ये इत्यस्मात् शब्दात् फलं कालः च अतिरिक्तः अर्थः क्रियापेक्षया प्रतीयते, एतावता न तस्य क्रियामात्रवाचकत्वहानिः। यद्यपि शिष्ये इत्यस्मात् शब्दात् फलस्य प्रतीतिः कालस्य प्रतीतिः च क्रियापेक्षया अतिरिक्तः जायते, तथापि तस्य क्रियामात्रवाचकत्वाभावात् न ततः धातुत्वम् अपैति। पंचकं धात्वर्थः इत्यस्मिन् पक्षे पंचकं धात्वर्थः इत्यस्मिन् सिद्धान्तभूतपक्षे कालस्य फलवद् धात्वर्थे एव अंतर्भावात्
धात्वर्थ व्यापारे विशेषणत्वेन च अन्वयात् अनुपसर्जनतया ततः क्रियायाः प्रतिपादनात् न तत्र क्रियावाचकत्व हानिः। किंच लडादयोपि प्रत्ययाः धात्वर्थानां द्योतका एव भवन्ति, धात्वर्थस्य कालस्य द्योतका एव भवन्ति इति। अतः एतेषां भावार्थकतिङन्तानां क्रियावाचकत्वस्य सुलभतया वादिगणपटितत्वदलानुपादाने क्रियावाचकत्वमात्रोक्तौ तेषां क्रियावाचकत्वस्य सत्वात् धातुसंज्ञा स्यात्। धातुसंज्ञायां सत्यां तत्र आदेशोपदेशेष्यति इति सूत्रेण शिष्ये इत्यत्र आत्वं च प्रसज्येत। अतः तद्दोष परिहृतये भ्वादिगणपटितत्वम् इति दलं निवेशनीयमेव। तन्निवेशे दोषपरिहारः कथमिति अग्रे निरूप्यते। एवं च भ्वादिगणपटितत्वम् इति दलं योजितम् अस्मिन् लक्षणे। तथा च लक्षणं पूर्वोक्तवत् सम्पन्नं भ्वादिगणपटितत्वे सति क्रियावाचकत्वम् इति। अस्मिन् लक्षणे भ्वादिगणपटितत्वम् इति दले योजिते सति भ्वादिगणपटितत्वे सति क्रियावाचकत्वं धातुत्वम् इति धातोः लक्षणं पर्यवस्यति इति कारणात् शिष्ये इत्यादीनां भावार्थकतिङन्तानां क्रियावाचकत्वेपि भ्वादिदशसु गणेषु शिष्ये इत्यादीनां भावार्थकतिङन्तानां कुत्रापि अपाठात् अविद्यमानत्वाच्च न तेषु धातुसंज्ञा प्रसक्तिः। तदेतदुक्तं भट्टोजिदीक्षितेन ग्रन्थे भ्वादयः किं हिरुक् पृथक् इत्याद्यव्ययानां शिष्ये इति भावार्थकतिङन्तस्य च मा भूत् इति। अतएव हिरुक् पृथक् इत्यत्र दोषमुक्त्वा धातुसंज्ञाय अतिप्रसक्तिमुक्त्वा तत्र क्रियावाचकत्वं नास्तीत्यभिप्रेत्य द्वितीय दूषणं प्रति अनुधावनं कृतं शिष्ये इति भावार्थकतिङन्तस्य च मा भूत् इति। तथा च दलद्वयमपि निवेशनीयम् अस्मिन् धातुलक्षणे। भ्वादिगणपटितत्वे सति क्रियावाचकत्वं धातोर्लक्षणम् इति दलद्वयमपि अपेक्षितमेव। इत ऊर्ध्वं शब्दरत्नोक्तदलप्रयोजनमधिकृत्य अत्र चर्चां कुर्मः। क्रियावाचकत्वदलसार्थक्यम् अत्र आदौ पश्यामः। क्रियावाचकत्वम् इति दलाभावे भ्वादिगणपटितत्वमात्रोक्तौ भ्वादिदशसु गणेषु दृश्यमानानां शब्दस्वरूपाणां धातुसंज्ञा भवति इत्यर्थः सिद्धः। तेन तावन्त यच्छब्दस्य या इति शब्दस्वरूपस्य भ्वादिदशसु गणेषु अन्यतमस्मिन् अदादिगणे पठितेन या इति शब्दस्वरूपेण तुल्यत्वात् तावन्त यच्छब्दस्यापि या इति शब्दस्वरूपस्यापि धातुत्वं स्यात्। तस्य धातुत्वे सति को दोषः इति चेत् सर्वनामसंज्ञकात् यच्छब्दात् द्वितीया बहुवचने शस् प्रत्यये कृते यद् शस् इति स्थिते अनुबन्धलोपे विभक्तिनिमित्तक कार्ये कृते त्यदाद्यत्वे पररूपे च कृते य अस् इति जाते अदन्तत्वात् स्त्रीत्वविवक्षायाम् अजाद्यतष्टापिति सूत्रेण टापि सवर्णदीर्घे च कृते या अस् इति जाते प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे च कृते यास् इति जाते सकारस्य सजशोरुः इति सूत्रेण ऋत्वे अनुबन्धलोपे तत्र रेफस्य खरवसानयोर्विसर्जनीयः इति सूत्रेण विसर्गे च कृते याः इति रूपं सम्पन्नं भवति। क्रियावाचकत्वम् इति दलाभावे इदं रूपं न स्यात्। या अस् इत्यवस्थायाम् अजादिप्रत्ययः सर्वनामस्थानसंज्ञक अतिरिक्त अजादिप्रत्ययः परत्र वर्तते इति कारणात् यचिभम् इति सूत्रेण भसंज्ञा भवति। यकारादिष्वजादिषु कप्रत्ययावदिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं स्याद् इत्यर्थकेन या इति तावन्त यच्छब्दस्वरूपस्य भसंज्ञायाः सत्वात् या अस् इत्यवस्थायां या इति शब्दस्वरूपस्य धातुत्वे आतो धातोः इति सूत्रेण आकारलोपः स्यात्। आकारान्तो यो धातुः तदन्तस्य भस्य अंगस्य लोपः स्यात् इति आतो धातोः इति सूत्रस्य अर्थः। या इत्यस्य भसंज्ञायाः सत्वात् आकारान्तं च इदमङ्गम्, अतः आकारान्तो यो धातुः तदन्तस्य भस्य अंगस्य लोपः स्यात् इत्यर्थकेन आतो धातोः इति सूत्रेण या इत्यत्र आकारलोपे कृते
यः इत्यनिष्टरूपं स्यात्। अतः एतदनिष्टरूपवारणाय क्रियावाचकत्वमिति दलं योजनीयम्। याः इत्यत्र आकारलोपवारणाय इतोपि उपायाः अत्र उक्ताः तन्निराकरणञ्च। अतः तत्र आकारलोपवारणं क्रियावाचकत्वम् इति दलयोजनेनैव सम्भवति इति अत्र निरूप्यते। अत्र शब्दरत्ने आकारस्य लोपापत्तिवारणप्रयासरूपः विचारः प्रस्तुतः। या इत्यत्र श्रूयमाणः आकारः स्त्र्यर्थकः टाप् प्रत्ययावयवः स्त्रीत्वरूपार्थनिमित्तकत्वात् टाप् प्रत्ययः बहिरङ्गः भवति। केवल शब्दनिमित्तकत्वात् लोपः अन्तरङ्गः। अतः अन्तरङ्गे लोपे कर्तव्ये अर्थनिमित्तकत्वेन बहिरङ्गस्य टापः असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषया असिद्धत्वात् नात्र लोपस्य प्रसक्तिः। अतः या इति शब्दस्वरूपस्य धातुसंज्ञायां सत्याम् अपि तत्र आकारस्य अदर्शनात् लोपविधायकशास्त्रदृष्ट्या बहिरङ्गशास्त्रदृष्ट्या आतो धातोः इति शास्त्रदृष्ट्या बहिरङ्गस्य टापः आकारस्य अदर्शनात् लोपस्य प्रसक्तिरेव न। अतः धातुसंज्ञायां सत्यामपि या इति शब्दस्वरूपस्य न दोषः इति आक्षेपः। त्रिभिः समाधानैः अयम् आक्षेपः परिह्रियते। अर्थात् अत्र आकारलोपः अवश्यं भवत्येव। अयम् आकारलोपश्च क्रियावाचकत्वम् इति दलयोजनेनैव परिहरणीयः इति च उच्यते। तानि समाधानानि इत ऊर्ध्वम्। आदौ प्रथमं समाधानम् अर्थनिमित्तकस्य बहिरङ्गत्वमेव नास्ति इति। अत्र प्रमाणं किम् इति चेत् उच्यते त्रयादेशे स्रन्तस्य प्रतिषेधो वक्तव्यः इति स्थानिवदादेशो णल्विधौ इत्यस्मिन् सूत्रे भाष्ये वार्तिकं दृश्यते। इदं वार्तिकमेव अर्थनिमित्तकस्य बहिरङ्गत्वं नास्ति इत्यत्र प्रमाणं भवति। तद्धि वार्तिकं त्रयादेशे कर्तव्ये तिस्रादेशे स्थानिवद्भाव प्रतिषेधं करोति। अर्थनिमित्तकस्य बहिरङ्गत्वे तद्वार्तिकं व्यर्थं भवति। कथमिति चेत् त्रिशब्दात् जस् प्रत्यये कृते त्रिशब्दस्य नित्यबहुवचनान्तत्वात् पुल्लिङ्गे त्रिशब्दात् जस् प्रत्यये कृते अनुबन्धलोपोत्तरं स्त्रीत्वरूपार्थनिमित्तकः तिस्रादेशः प्रवर्तते। विभक्तिनिमित्तकः त्रयादेशश्च प्रवर्तते। तिस्रादेशविधायकं सूत्रं तावत् त्रिचतुरोः स्त्रियां तिस्रचतस्र इति। त्रयादेशविधायकं सूत्रं तावत् त्रेस्त्रयः इति। तिस्रादेशस्तावत् स्त्रीत्वरूपार्थनिमित्तकः। त्रयादेशस्तु केवलं विभक्तिनिमित्तकः। विभक्तौ परायां त्रिशब्दस्य त्रयादेशो भवति इत्यर्थः। एवं च अर्थनिमित्तकत्वेन तिस्रादेशस्य बहिरङ्गत्वं भवति। अतः आदौ त्रयादेशः प्रवर्तते। त्रयादेशे कृते त्रय अस् इति जाते तत्र त्रयादेशे स्थानिवद्भावेन त्रिशब्दत्वम् अतिदिश्य पुनः तिस्रादेशः आशङ्क्यते। तिस्रादेशं कृत्वा स्थानिवद्भावेन तिस्रादेशे कृते तिस्र अस् इति जाते अस्याम् अवस्थायां पुनः स्थानिवद्भावेन तिस्रादेशे त्रिशब्दत्वम् अतिदिश्य त्रयादेशः आशङ्कितः। अस्याम् अवस्थायां स्थानिवद्भावनिषेधार्थं वचनमिदम् आरब्धं दृश्यते। परन्तु तिस्र अस् इति जाते अस्याम् अवस्थायां लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति परिभाषया पुनः त्रयादेशस्य प्रवृत्तिवारणस्य संभवात् वार्तिकं व्यर्थं स्यात्। परन्तु आरब्धमित्यतः अर्थनिमित्तकस्य बहिरङ्गत्वाभावेन आदावेव तिस्रादेशे कृते तदानीं स्थानिवद्भावेन प्रवृत्तत्रयादेशवारणाय वार्तिकमिदं सार्थकं दृश्यते। अतः अर्थनिमित्तकस्य बहिरङ्गत्वमेव नास्ति इत्यायाति। तेन किं सिद्धं? या इत्यत्र प्रवृत्तो यो टाप् प्रत्ययः स्त्रीत्वरूपार्थनिमित्तकः तस्य बहिरङ्गत्वमेव नास्ति आतो धातोः इति शास्त्रदृष्ट्या। अतः टाप् प्रत्ययस्य बहिरङ्गत्वाभावात्
असिद्धं बहिरंगमन्तरेङ् इति परिभाषायाः प्रवृत्तिरपि अत्र भवितुं नार्हति। अतः लोपे कर्तव्ये बहिरंगस्य टापः असिद्धत्वाभावात् सिद्धत्वात् आकारलोपः प्रवर्तेत एव। अतः तद्दोषवारणाय क्रियावाचकत्वम् इति दलं योजनीयमेव। अथ द्वितीयं समाधानं कथम् अत्र दोषः परिहृतौ भवति इति पश्यामः। नाजानन्तर्ये बहिष्त्वप्रक्लिप्तिः इति काचित् परिभाषा वर्तते। अव्यवहित अज्निमित्तके अन्तरङ्गे कार्ये कर्तव्ये जातस्य बहिरंगस्य बहिरंगत्वं नास्ति इति तस्याः परिभाषायाः अर्थः। इदानीं टापः बहिरंगत्वमेव वार्यते अन्तरंगे लोपे कर्तव्ये। आतो धातोः इति सूत्रविहितः यः आकारलोपः सः अव्यवहित विभक्त्यवयव अज्निमित्तक अंतरंग कार्यभूतः भवति। अतः अव्यवहित अज्निमित्तक कार्यत्वात् आतो धातोः इति इदं सूत्रम् अंतरंगम्। तादृश अंतरंगे कार्ये कर्तव्ये बहिरंगस्य बहिरंगत्वं निषिध्यते नाजानन्तर्ये बहिष्त्वप्रक्लिप्तिः इति परिभाषया। अतः स्त्रीत्वरूपार्थनिमित्तकस्य टापः बहिरंगत्वं वक्तुं न शक्यते एतादृश अंतरंगे कर्तव्ये। अतः आतो धातोः इत्यन्तरंगं प्रति तस्य बहिरंगत्वमेव नास्ति, टापः बहिरंगत्वमेव नास्ति इत्यायाति। अतः तृतीयं समाधानम् आतो धातोः इति सूत्रविहित आकारलोपस्यापि बहिरंगत्वात् असिद्धं बहिरंगमन्तरङ्गे इति परिभाषाया अप्रवृत्तिरिति। स्त्रीत्वरूपार्थापेक्षया बहिर्भूत संख्यानिमित्तक विभक्तिनिमित्तक भसम्यानिमित्तकत्वेन लोपस्यापि बहिरंगत्वमेव सिद्ध्यति। तथा च टाप् प्रत्ययोपि बहिरंगः आकारलोपोपि बहिरंगः। अतः असिद्धं बहिरंगमन्तरङ्गे इति परिभाषायाः प्रवृत्त्यवसर एव नास्ति। अतः असिद्धं बहिरंगमन्तरङ्गे इति परिभाषया आकारलोपवारणं संभवति इति चेत् न। अतः पूर्वोक्त्या युक्त्या अयम् आकारलोपः परिहर्तुं शक्यते इति चेत् न। अतः आकारलोपः वारणीयश्चेत् या इति शब्दस्वरूपस्य धातुसंज्ञा वारणीया। तस्य धातुसंज्ञा वारणद्वारा इव तदवयव आकारस्य लोपः वारयितुं शक्यते। अतः तस्य धातुसंज्ञा निवृत्तिः क्रियावाचकत्वदलनिवेशनेनैव संभवति। अतः क्रियावाचकत्वम् इति दलं योजनीयमेव। पुनः अत्र प्रकारान्तरेण या इति शब्दस्वरूपस्य धातुसंज्ञावरणाय कश्चन प्रयासः क्रियते। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति काचित् परिभाषा अस्ति। तया परिभाषया या इत्यत्र धातुसंज्ञावारणस्य प्रयासः क्रियते। या इति यत् शब्दस्वरूपं वर्तते टाबन्तं तस्य शब्दस्वरूपस्य आकारस्य लोपः अनया परिभाषया वारयितुम् अशक्यः। आतो धातोः इति सूत्रेण धात्ववयवस्य आकारस्य लोपः विधीयते। टाबन्तस्य या इति शब्दस्वरूपस्य वादिगणपठिततुल्यत्वेपि अयं लाक्षणिकः। यच्छब्दात् त्यदाद्यत्वे पररूपे अजाद्यतष्टाप् इत्यादीनां लक्षणानां सूत्राणां संचारणेन निष्पन्नोऽयं शब्दो भवति। अतः लक्षणप्रतिपदोक्तयोः ग्रहणे प्रसक्ते प्रतिपदोक्तस्यैव ग्रहणम् इत्यतः लाक्षणिकस्य टाबन्तस्य या इति शब्दस्वरूपस्य अत्र धातुशब्देन न ग्रहणम्। अस्य वादिगणपठिततुल्यत्वेपि अस्य रूपस्य अस्य लाक्षणिकत्वात् तस्य धातुसंज्ञा न भवति इत्युच्यते। तद्धातुसंज्ञाया अभावात् आतो धातो इत्यनेन आकारस्य लोपस्य प्रसक्तिरपि नास्ति इति आक्षेपः कृतः। परन्तु तद्न युक्तं। लक्षणप्रतिपदोक्तपरिभाषा संचारेण या इत्यस्य शब्दस्वरूपस्य धातुसंज्ञावारणं न समीचीनं। यदि तथा स्यात् धातुसंज्ञा विधायके सूत्रे लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषाया संचारे भ्वादिषु दशसु गणेषु लाक्षणिकानामपि केषाञ्चन शब्दस्वरूपाणां धातुसंज्ञकानां दर्शनात् तेषामपि इष्यमाणा धातुसंज्ञा न स्यात्। उदाहरणाय ष्ठा गतिनिवृत्तौ इति धातुः वर्तते। तत्र शकारस्य धात्वादेशः शस्सः इति सूत्रेण सकारादेशः क्रियते। तर्हि ष्ठा इति शब्दस्वरूपं लक्षणेन संपन्नं शब्दस्वरूपं वर्तते। अतः तस्यापि लाक्षणिकत्वात् तस्य धातुत्वं न स्यात्।
अतः वादिदशसु गणेषु लाक्षणिकानामपि शब्दस्वरूपाणां धातुसंज्ञकानां दर्शनात् तेषां विष्यमाणा धातुसंज्ञा न स्यादिति कारणात् भुवादयो धातवः इत्यस्मिन् सूत्रे लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषा नैव सञ्चारणीया। अतः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषा सञ्चारेणापि ताबन्तस्य या इति शब्दस्वरूपस्य आकारस्य लोपः वारयितुम् अशक्यः। तत्र धातुसंज्ञा भवत्येव। अतः तत्र आकारलोपः वारणीयश्चेत् धातुसंज्ञावारणद्वारैव। तस्य धातुसंज्ञावारणं च क्रियावाचकत्वदलनिवेशनेनैव सम्भवति इति अत्र क्रियावाचकत्वदलनिवेशनस्य दार्ढ्यं प्रतिपादितम्। इतः ऊर्ध्वं क्रियावाचकत्वदलयोजने कथमयं दोषः परिहृतो भवति इति पश्यामः। अस्मिन् धातुलक्षणे क्रियावाचकत्वम् इति दले योजिते वादिगणपटितत्वे सति क्रियावाचकत्वं धातुलक्षणम् इति पर्यवस्यति। इदानीं केवलानां वादिदशसु गणेषु पठितानां शब्दस्वरूपाणां धातुसंज्ञा न अपि तु क्रियावाचकत्वं च तेषाम् अपेक्षते। तादृशानाम् उभयविधानां वादिषु दशसु गणेषु पठितानां शब्दस्वरूपाणां येषां क्रियावाचकत्वं च वर्तते तेषामेव धातुसंज्ञा इत्यर्थः सिद्ध्यति। अतः तावन्त यच्छब्दस्य या इति शब्दस्वरूपस्य क्रियावाचकत्वाभावात् वादिगणपठिततुल्यत्वेपि न धातुसंज्ञा। अतः आतो धातो इति सूत्रेण आकारस्य लोपोपि अत्र भवितुं नार्हति। तथा च वादिगणपठितत्वे सति क्रियावाचकत्वमिति धातुलक्षणे दलद्वयमपि निवेशनीयमेव। अत्र विषये भट्टोजिदीक्षित हरिदीक्षितयोः मतभेदः न दृश्यते। उभावपि क्रियावाचकत्वमिति दलस्य समानमेव प्रयोजनं कथयतः। इतः परं वादिगणपठितत्वम् इति दलस्य प्रयोजनं पश्यामः। वादिगणपठितत्वदलाभावे कः दोषः इति। वादिगणपठितत्वमिति दलाभावे क्रियावाचकत्वमात्रोक्तौ हिरुक् पृथक् इत्यादीनाम् अव्ययानां धातुसंज्ञा स्यादित्युक्तम्। हिरुक् पृथक् इत्याद्यव्ययानां क्रियावाचकत्वे तेभ्यः तिङ् प्रत्ययाः स्युः इत्यापत्तिः दता। क्रियायाः वाचकः क्रियावाचकः साध्यत्वेन प्रतीयमान क्रियाया बोधक एव क्रियावाचक इति कथ्यते इत्युक्त्वा हिरुक् पृथक् इत्यादीनाम् अव्ययानां क्रियावाचकत्वं नास्ति। हिरुक् पृथक् इत्यादिभ्यः अव्ययेभ्यः क्रियायाः प्रतीतावपि न सा क्रिया साध्यत्वेन प्रतीयते। यतः साध्यत्वेन यत्र क्रिया प्रतीयते सैव अत्र क्रियावाचक शब्देन स्वीक्रियते। अतः हिरुक् पृथक् इत्यादिभ्यः अव्ययेभ्यः क्रियायाः प्रतीतावपि न सा क्रिया साध्यत्वेन प्रतीयते अपितु सिद्धत्वेनैव प्रतीयते। अतः अत्र सूत्रे क्रियावाचक शब्देन न तेषां ग्रहणं संभवति। अतः द्वितीयं दूषणमुक्तं ग्रन्थकर्त्रा तच्च शिष्ये इत्यादीनां भावार्थकतिङन्तानां धातुत्वं स्यादिति। तस्य धातुत्वे का हानिः इति चेत् तदप्युक्तम् आदे च उपदेशेषिति सूत्रेण आत्वं स्यादिति। तथा च शिष्ये इत्यस्य धातुत्वे तस्य च एजन्तत्वात् अत्रापि आत्वं स्यादित्यनिष्टरूपं स्यात्। अतः तद्दोषवारणाय वादिगणपठितत्वमिति दलं निवेशनीयमेव इति। वादिगणपठितत्वदलयोजने तद्दोषवारणं। वादिगणपठितत्वम् इति दले योजिते सति वादिगणपठितत्वे सति क्रियावाचकत्वं धातुत्वमिति धातुलक्षणं पर्यवस्यति। एवं च शिष्ये इत्यादीनां भावार्थकतिङन्तानां क्रियावाचकत्वेपि वादिषु गणेषु तेषां शिष्ये इत्यादीनां भावार्थकतिङन्तानाम् अपाठात् अविद्यमानत्वात् वा न तेषु धातुसंज्ञा प्रसक्तिः। अतः वादिगणपठितत्वमिति दलं निवेशनीयमेव। अत्र शब्दरत्नोक्त वादिगणपठितत्वदलप्रयोजनम् उच्यते। अत्र विषये भट्टोजिदीक्षित हरिदीक्षितयोः मतभेदः दृश्यते। शब्दरत्नकारस्तु प्रयोजनान्तरम् अभिधत्ते। तस्य कारणं तु दीक्षितोक्त प्रयोजने किंचित् अस्वारस्यमेव। तच्च शिष्ये इत्यस्य धातुसंज्ञायां सत्यामपि न तत्र आत्मप्रसक्तिः। यतः उपदेशे एजन्तस्य धातोः आत्वं स्यात् न तु शिति इति आदे च उपदेशे शिति इति सूत्रस्य अर्थः। एवं सति शिष्ये इत्यस्य एजन्तत्वेपि उपदेशे तस्य एजन्तत्वाभावात्
न तत्र आत्मप्रसक्तिः। तत्र श्रूयमानः यः एकारः सः लिडादेशः। लिटस्तधयोरेशिरेच् इति सूत्रेण विहितः एषादेशः। तस्य उपदेशावस्थायाम् एजन्तत्वात् तत्र एत्वं स्यादिति वक्तव्यं, परन्तु तस्य एत्वापादनम् असम्भवं, यतः तस्य षित्परकत्वाभावात्। तथा सति शिष्ये इत्यस्य धातुसंज्ञायां सत्यामपि न तत्र आत्मप्रसक्तिः इति कारणात् भ्वादिगणपठितत्वमिति दलस्य अन्यत् प्रयोजनमेव वक्तव्यं। तच्च प्रयोजनं किमिति चेत् आणवयति वट्टयति इत्यादीनाम् अपभ्रंशाणां क्रियाबोधकानां धातुत्वं स्यादिति। एवं सति तेषां च शास्त्रसम्मतत्वात् तेषां च साधुत्वम् आपद्येत। तद्दले निवेशिते तु तेषां क्रियाबोधकत्वेपि न भ्वादिदशसु गणेषु पाठात् तेषां धातुसंज्ञा वार्यते। एवं अपभ्रंशाणां धातुसंज्ञावारण प्रयोजनमेव भ्वादिगणपठितत्वदल प्रयोजनम् इति शब्दरत्नकारस्य आशयः। अतएव अपभ्रंशाणां धातुसंज्ञावारण प्रयोजनमेव भ्वादिगणपठितत्वदल प्रयोजन कथनावसरे भ्वादय किं हिरुक् पृथक् इत्याद्यव्ययानां शिष्ये इति भावार्थक तिङन्तस्य च माभूत् इत्यत्र च शब्देन संगृहीतम् इति दीक्षिताशयमपि समर्थयति अत्र शब्दरत्नकारः। तथा च शब्दरत्नकार दिशा भ्वादिगणपठितत्वम् इति दलम् आणवयति वट्टयति इत्यादीनां क्रियावाचकानाम् अपभ्रंशाणां धातुसंज्ञावारणाय। अस्मिन् विषये मूलकारस्य आशयमपि च शब्देन समर्थयति। तथा च धातुलक्षणे अस्मिन् भ्वादिगणपठितत्वं क्रियावाचकत्वम् इति एतद् दलद्वयमपि अवश्यं निवेशनीयमेव इति निर्णयः इति शम्।